वंदे शंभुमुमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे वंदे भक्त जनाश्रयं च वरदं वंदे शिवं शंकरं वंदे भक्त जनाश्रयं च वरदं वंदे शिवं प्रयतो भूत्वा मम तात युधिष्ठिरा प्राञ्जलिः प्राप विप्रशी नाम संग्रहमादितः प्राञ्जलिः प्राप विप्रशी नाम संग्रहमादितः उपमन्युवाच ब्रह्म प्रोक्तैः ऋषि प्रोक्तैः वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तंडिना भक्त्या कृतैर्वेद कृतात्मना यथोक्तैः साधुभिख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवदं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् ब्रह्म प्रोक्तै सनातनम् वक्षेहि यदुकुलश्रेष्ठ श्रुणुष्वावहितो मम वरयेनं भवं देवं भक्तस्त्वं परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम् सख्यं विस्तरात् कृत्स्नम् वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतेनापि वर्षशतैरपि यस्यादिमध्यमां तानि गम्यं तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणां काक्येन माधव किं तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं पक्षे प्रसादात्तस्य धीमतः अप्राप्य तु ततो न शक्यस्तोतुमीश्वरः यदा तेनाभ्यसुज्ञातस्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योने महात्मनः नाम्ना किञ्चित् समुद्देश्यं वक्षामव्यक्तयोनिनः
swarupasya dhimatah. Naamnam kinchis samuddesyam vakshamahyuttayoninah varadasya varenyasya viswarupasya dhimatah. Srununamnam jayam krishna yaduttam padmayoninah yanyaha prapitamaha tani nirmadhya manasa dadbho grutam ibo dhrutam giresaram yadha hema pushpasaram yadha madhu dhrutasaram yadha mandaha tadaitasaram adbhutam Chaturveda samanvita prayatnena adhigantavyam dharyam cha prayatatmana manvaryam paushtikam chaiva rakshognam pavanam mahat idam bhagyaya datavyam sriddhaya nastikaya cha Nasraddhadana rupaya Nastikaya jitatmane Yascha bhyasuyate devam Karanatmanam isvaram Sakrushna narakam yati Sahapurvai sahatmajaihi Idam dhyanamidam yogamidam dheyam anuttamam Idam japyamidam jnanam rahasyamidam uttamam Yam jnatvatyanta kalepi gacheta paramangatim pavitram Sarvaloka pitamahah Sarvastavanam rajatve Divyanam samakalpayat Tada prabhruti chaivaya Ishvarasya mahatmanah Stavarajaya dikhyato Jagatyamara Brahmalokadayam swarge stavarajovataritah yatastandihi pura prapya tena tandi kruto bhavet swarga chaivatra bhulokam tandina yavataritah Sarva papa pranasyanam Nigadishye mahabaho stavanam uttamam stavam Brahmanam api yad brahma Paranam api yad param Tejasam api yad teja Tapasam api yad tapah Shantanam api yasyanto Dyutinam api yadyutih Damtanam api yodamto Dhimatam api yachadhih Devanam api yodema Rushinam api yaskrushih Prabha Prabhavatamabhi
bhavanti yatah punah sarva bhuta bhutasya adasya mita tejasah ashtottara sahasram tu namnam sarvasya me shrunu ashtottara sahasram tu namnam sarvasya me shrunu yet shrutva manuja vyaghra sarva Shrutva manuja vyadhra sarva kamana vapyasi iti sri siva sahasrama stotra pithika samapta om sri siva sahasrama Varo varado maraha sarvatma sarva vikyata sarva sarva karo bhavaha jati channi sikhandi cha sarvanga sarva bhavana harascha harinakshascha Sarvabhuta harah prabhuh Pravruttischa nivruttischa Niyatasya shvato dhruvah Smashanavasi bhagavan Kacharo gocharo dhanah Abhivadyo mahakarma Tapasvi bhuta bhava Maharupa Mahakayo Vrusharupa Mahayasaha Mahatma Sarvabhutatma Visvarupa Mahahanuhu Lokapalom Tarhitatma Prasado Nilalohitaha Pavitram cha mahamscheiva niyamo niyamasritaha sarvakarma svayambhuto adiradikaro nidhihi sahasraksha vishalaksha somo nakshatra sadhakaha chandra suryasya nihi keturgraho Rahavatirvadaha Chandra Suryasya Nihi Ketur Graho Rahavatirvadaha Adiram Tolayaha Tatta Mrugavanarpano Nagaha Mahatapa Ghoratapa Adino Dinasadhakaha Sambascharaka Yogi Yojo Mahabijo Mahareta Mahabalaha Suvarnareta Sarvajna Subija Bija Vahanaha Dasa Bahustva Nivisho Nidakanta Umapatihi Visvarupa Svayam Sreshtho Balabiro Balogana
दिग्वासाः कामयेव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धम्मी बाणहस्तः कपालवान् असने सदग्ने खड्गे तेजस्तेजस्करो निधिः मुष्णीषि च सुभद्रश्च बुधग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्ध्यपि ऊर्ध्वनेता ऊर्ध्वलिङ्गो ऊर्ध्वसायी नभस्थलः त्रिजटीक्षीरवासाश्च रुद्रसेनापतिर्विभुः महश्चरो नक्तम् चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्च दुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो निह निरालयः सहस्रहस्तो विजयो व्यवसायो यतं द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो तेजोपहारी बलः मुदितोर्ध्वो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधः वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महासनः विश्वक्षेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञसमुद्रो बडवामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयद्वादवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्तगो बली वैणवी पणनीताणि कलिकालकटङ्कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः
लिंगाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः संकल्पश्च गौतमो धनिजागरः दम्भो ह्यदम्भो वैदम्भो वस्यो वसकरः कलिः लोककर्ता पशुपतिः महाकर्ता ह्यनौषधः अक्षरम् परमम् ब्रह्मा बलवान् चक्रयेव च नीतिर्य नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो धत्व मित्रजित् वेदाकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वसीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रोहुतो हविः वृषणः शङ्करो नित्यम् वर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः बुस्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तपो महाकर्णो महाष्टश्च महाहनुः महानाशो महाकम्भुर्महाग्रीव श्मशानभाक् महावक्ष महोरस्तोह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वा महामुखः महानभो महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशेषः सामान्य ऋक्सहस्रामिदेक्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तदा अमोघार्धः प्रसादश्च अभिगम्य सुदस्य नः उपकारः प्रियः सर्वः कनकः काञ्चनक्षविः नाभिर्नन्दिकरो भावः पुष्करः स्तपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तम्
निश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारधिः भस्माशयो भस्मगोप्त भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्टो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः विशालशाखस्ताम्रोष्टो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परो परः गन्धर्वो यदिति स्ताक्ष सुविज्ञेयः सुशारदः परस्वधायुरो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञकारिः स कामारीः महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्भुज्यो निराभश्च चेकितानो कविस्तथा अजैकपाच्यकापाणी त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः कन्दो वैश्रवणास्तदा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुः यमा सविता रविः उषङ्गुश्च विधाता च मां धाता भूतभावनः विभुर्वन्न विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रोऽनिलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचं च रे कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्तः सदसत्सर्वरत्नविदे कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादः सिंहदष्ट्रः सिंहगः सिंहवाहनः
ما جلت كالها كالو لوك هيدستره سارم غون بچكران دها كيتو مالي سبحانها بھوتان يو بھوت پتی اهو راتر منندتها واحدا سلو بھوتانا نلیسچ ویبھر بھوها अमोघ संयतोऽप्यस्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः शत्रुतश्च युगाधिपः गोपाली गोपतिर्ग्रामो गोचर्मवचनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो अप्सरोगणसेवितः महाकेतुर्महाधातुर्मैकसानुचरश्चरः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परधीपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिविषु पर्वणा आषाढश्च सुषाढश्च ध्रुवोधहरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारी विमर्शश्च सर्वलक्षणदक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानविते मूलं विशालोह्यमृतो व्यक्ता व्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागः नो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमानो महामानः शशिहरिसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिनेत्रश्च विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुध सहः निवेदनः सुखा जातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्धानो बहुलो वायुः सकलः सर्वलोचनः
संहर नोमः क्षत्रं सुक्षत्रो विख्यातो लोक सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रबुद्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्मात्मा शतघ्नी पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेजा स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिः अन्तरात्मा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहाश्रग्मी नीलमौळिः पिनाकभृते उमापते उमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहाश्वनः महाप्रसादो दमनः जत्रुः श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृते सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कला काष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजम् लिङ्गमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तम् पिता माता पितामहः स्वर्गद्वारम् प्रजाद्वारम् मोक्षद्वारम् त्रिविष्टपम् निर्वाणम् आह्लादनम् चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः
सिंहोनरर्षभः विबुधोग्रवरसूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तस्थोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रुराजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूताध्वो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्मा भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति उत्तरपीठिका यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः स्तोतव्यमर्च्यं वन्द्यं च तत्प्रोष्यति जगत्पतितं भक्त्या त्वेवं पुरस्कृत्य मयो यज्ञपतिर्विभुः ततोऽभ्यनुज्ञा सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतदि परमं ब्रह्मपरं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः स्तुत्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तदैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्नमीशानां परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामित तेजसः शयाना जाग्रमाणश्च प्रजन्मुपविशस्तदा उन्मिषन्निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वतः श्रावयन्तश्च तदयन्तश्च ते भवम् स्तुवन्तः स्तूयामानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोऽपि गतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते
भक्तिरव्यभिचारिणि तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणा येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सद्भावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवश्च नो देवः संसारात् तां समुद्धरेत् एव मन्ये विकुर्वन्ति देवा संसारमोचनम् मनुष्याणां हृदे देवं नान्याशक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासा स्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयात् गीयते च स बुद्धेत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ति एकभक्त्या तु शङ्करे गतिं तथा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्जमेकं चरेद्भक्तः प्राप्नुयादीक्षितं फलम् एतद्रहस्यं परमम् ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तं विभागमत् महता तपसा प्राप्तं तण्डिना ब्रह्मसद्मने तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अहवैवस्वतो यमः मार्कण्डेयाय वार्षेय नाचिकेतोऽभ्यभाषतः मार्कण्डेया मया प्राप्तो नियमेन जनार्दनः तवाप्यहममित्रघ्नस्तवम् दद्याम्यविश्रुतम् स्वर्गमारोग्यमायुष्यम् धन्यं वेदेन सम्मितम् न्यासविघ्नम् विकुर्वन्ति दानवा यक्ष राक्षसाः पिशाचाया तु धाना वा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्ष्यन्तु सो स्वमेध फलं लभेत् अभग्नयोगो वर्ष्यन्तु सो स्वमेध फलं लभेत् सो स्वमेध फलं लभेत्।